दशकं 57 रामसख क्वापि दिने कामद भगवन् गतो भवान् विपिनं सोनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकम् आगमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिरदयाळुः दैत्यप्रलम्बनाम प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समं निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतम् अन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूतगं स्वदैततरं श्रीदामानम् अदत्ताः पराजितो भक्तदासतां प्रतयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितप्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागादे यद्रूपात् स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलम् आलिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे करक्लेशान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।